महावीचिभिरान्दोलितं कालिन्दीतटकुञ्जमन्दिरवरालिन्दे मनो विन्दतु। श्रीगुरुभ्यो नमः। श्रुतौ तत्र तत्र आत्मविदां वर्णनानि लभ्यन्ते। ब्रह्मवेद ब्रह्मैव भवति तरति शोकम् आत्मवित्, तत्र को मोहः कः शोकः एकत्वम् अनुपश्यतः इत्यादौ आत्मज्ञानिनः एव वर्णनं दृश्यते। तत्र जीवन्मुक्तिः नाम का, तदुपायाः के, जीवन्मुक्तानां लक्षणानि कानि इत्यादिः सर्वोऽपि विषयः परमकारुणिकैः विद्यारण्यमुनिभिः स्वीये जीवन्मुक्तिविवेकः इत्याख्ये ग्रन्थे सप्रपञ्चं निरूपितः। तद्गतौ वासनात्रैविध्यम् आध्यात्मिक्यः सप्तभूमिकाः इति विषयौ अद्यात्र सभायां यथामति प्रस्तोतुं प्रयते। तत्र आदौ वासनात्रैविध्यम्। जीवन्मुक्ति साधनानि त्रीणि: तत्त्वज्ञानं, मनोनाशः, वासनाक्षयः इति। तत्र वासनाभेदः महर्षि वाल्मीकिना दर्शितः। वासना द्विविधा प्रोक्ता, शुद्धा च मलिना तथा। मलिना जन्म हेतु स्यात्, शुद्धा जन्म विनाशिनी। तत्र मलिना वासना पुनः त्रिविधा: लोकवासना, शास्त्रवासना, देहवासना चेति। तत्र आदौ लोकवासना। सर्वे जना यथा मां न निन्दन्ति, यथा वा स्तुवन्ति, तथैव सर्वथा आचरिष्यामि इत्यभिनिवेशः लोकवासना इत्युच्यते। तस्याः सम्पादयितुम् अशक्यत्वात् मलिनत्वम्। अतः लोकवासनायाः मलिनत्वम् अभिप्रेत्य योगीश्वरस्य तुल्यनिन्दास्तुतित्वं मोक्षशास्त्रेषु वर्णितम्। लोकवासना इत्युक्ते सर्वे जनाः मां सर्वदा स्तुवन्तु इति। एतत्तु कदापि भवितुं नार्हति। तत्र प्रसिद्धम् उदाहरणं रामस्यैव। रामः कीदृशः, तथापि तत्र लोकापवादः कथञ्चित् आगत एव। एवमेवं लोकवासनायाः अर्थः एतादृशः उक्तः, स च अर्थः सम्पादयितुं न शक्यते। अत्र वैपरीत्यक्रमेण कारणत्वमस्ति। आदौ वासनाक्षयः, तदनन्तरं मनोनाशः, तदनन्तरं तत्त्वज्ञानं, मोक्षः। एवं सत्यं। परम्परया कारणत्वम् अस्ति चेदपि तस्य कारणमित्येव संज्ञा तत्र परंपरया कारणत्वं प्रयोजकत्वं परंपरया कारणत्वं अस्ति एव, तदेव उक्तम्। वार्तक्ये आग्रहस्तु न कृतः, इदं त्रयमपि आवश्यकमिति तत्सर्वम् इदानीं ज्ञाने एव अन्तर्भवति। ज्ञाने अन्तर्भवति इत्युक्ते ज्ञानोत्पत्त्यर्थं प्रक्रिया या उच्यते तत्रैव अन्तर्भवति। ज्ञानमेव कारणं। तदेव सर्वत्र श्रुत्यादौ ज्ञानमेव खलु। ज्ञानादेव मोक्षः इत्येव सर्वत्र प्रसिद्धिः। तत्र द्वाराणि कानिचन भवितुमर्हन्ति, तानि द्वाराणि अत्र उक्तानि।
ज्ञानं प्रत्येव एतेषां कारणं। ज्ञानं कारणमिति अस्ति वा तदेव प्रसिद्धं ज्ञानादेव मोक्षः इति। परन्तु कानिचन द्वाराणि तत्र भवन्ति तानि द्वाराणि अत्र उक्तानि। इदानीं वासनाक्षयः उच्यते। वासनाक्षयः ज्ञानं प्रति कारणं। न विचारः भवतु इदानीमेव प्रतिज्ञावाक्यमेव अस्ति अत्रैव चर्चा अग्रे गच्छति। द्वितीया शास्त्रवासना सा च त्रिविधा पाठव्यसनं बहुशास्त्रव्यसनम् अनुष्ठानव्यसनं चेति। पाठस्य व्यसनं भरद्वाजे अवगम्यते। स हि पुरुषायुषत्रयेण बहून् वेदान् अधीत्य इन्द्रेण चतुर्थायुषि प्रलोभितः तत्रापि परिशिष्टवेदाध्ययनाय उद्यमं चकार। तस्यापि पाठस्य अशक्यत्वात् मलिनवासनात्वम्। ताञ्च शक्यताम् इन्द्रः प्रतिबोध्य पाठान् निवर्त्य ततोप्यधिकपुरुषार्थाय सगुणब्रह्मविद्याम् उपदिदेश। द्वितीया बहुशास्त्रव्यसनं पाठव्यसनं बहुशास्त्रव्यसनं तच्च कावशेयगीतायाम् उपलभ्यते। दुर्वासा मुनिः बहुविध शास्त्रपुस्तकभारैः सह महादेवं नमस्कर्तुम् आगतः। तत्सभाया मुनिना नारदेन भारवाही गर्दभसाम्यम् आपादितः। कोपात् पुस्तकानि लवणाणवे परित्यज्य महादेवेन आत्मविद्यायां प्रवर्तितः इति। आत्मविद्या च अनन्तर्मुखस्य गुरुकारुण्यरहितस्य न वेदशास्त्रमात्रेण उत्पद्यते। तथा च श्रुतिः नायम् आत्मा प्रवचनेन लभ्यो न मेधया न बहुना श्रुतेन इति। कठे अन्यत्राप्युक्तं मुक्तिकोपनिषदि अधीत्य चतुरो वेदान् धर्मशास्त्राण्यनेकशः ब्रह्मतत्त्वं न जानाति दर्वीपाकरसं यथा। तृतीयम् अनुष्ठानव्यसनं तच्च विष्णुपुराणे निदाघस्य उपलभ्यते। निदागो हि ऋभुणा पुनः पुनः प्रबोध्यमानोऽपि कर्मश्रद्धाजाड्यं चिरन् न जहौ। निदागः पात्रविशेषः, तस्य विवरणम् अग्रे आगमिष्यति। वासिष्ठरामायणे दाशूरश्च अत्यन्तश्रद्धाजाड्येन अनुष्ठानाय शुद्धप्रदेशं भूमौ न क्वाप्युपलेभे। अस्याश्च कर्मवासनायाः पुनर्जन्महेतुत्वात् मलिनत्वम्। दर्पहेतुत्वादपि शास्त्रीयवासनायाः मलिनत्वम् उच्यते। स्थलं न लब्धम् इति तावती इत्युक्ते यथा इदानीं सर्वं शुद्धं भवेत् इति तस्य आसीत् दाशूरः यः, तादृशं तु भूमौ कुत्रापि गच्छति चेत् अत्यन्तं शुद्धं 100% प्योर् इति। इत्युक्ते तेन अनुष्ठानं कर्तव्यं, यागादिकं सम्पादनीयं, तत्र शुद्धप्रदेशः आवश्यकः इति सामान्यनियमः। बहुशास्त्रव्यसनं तत्र शास्त्र अध्ययने एव तस्य महती रुचिः आसीत्। तद्वदत्र अनुष्ठाने एव महती रुचिः अस्ति चेत् तदानीम् अनुष्ठानवासना इति निधागस्य तथैव अस्ति। निधागः तत्र शुद्धतायां खलु अर्थः भिन्नः। उदाहरणं भिन्नमिति अस्य कृते तत् सम्यक् न भवति। बहुनाम् अत्यन्तं शुचिः भवेदिति भवति खलु, तत्र वासना तेषाम्। अनुष्ठानवासना इत्यस्य इदम् उदाहरणं न। शुचित्वम् इति अनुष्ठानस्यैव एकम् अङ्गं परिकल्प्य तथादृशी वासना इति उक्तम्। एवं कर्मानुष्ठाने एव प्रतिरोधः जातः। कर्म एव आचरति आजीवनमिति तदानीं कर्मवासना इति। तद् सः अर्थः अस्ति एव। तदर्थमेव एकम् उदाहरणं किमपि अस्ति।
किमिति कर्म एव आचरति इति निदागः तादृशः। तस्य विवरणम् अग्रे किञ्चित् निमिषानन्तरम् आगमिष्यति। वासना तु उपक्रमे एव प्रतिबन्धिका अस्ति, कर्मणाम् उपक्रमे। तदेव वदामि, वासना इदानीं कर्मणाम् आरम्भणे एव प्रतिबन्धिका अस्ति, कर्मानुष्ठान आरम्भे एव प्रतिबन्धिका। दर्पहेतुत्वादपि शास्त्रीयवासनायाः मलिनत्वम् उच्यते। श्वेतकेतुः अल्पेन कालेन सर्वान् वेदान् अधीत्यापि पितुरपि पुरतो विनयं न चकार इति छान्दोग्य 6 पठन्ति। अतः शास्त्रवासना मलिना इति। तृतीया देहवासना, सापि आत्मत्वभ्रान्ति, गुणाधानभ्रान्ति, दोषापनयन भ्रान्तिभेदात् त्रिधा। तत्र आत्मत्वं भाष्यकार उदाजहार, देहमात्रं चैतन्यविशिष्टम् आत्मेति प्राकृता जनाः लोकायतिकाश्च प्रतिपन्नाः इति। देहस्य आत्मत्वं तावत् अप्रामाणिकत्वात् अशेषदुःखहेतुत्वाच्च मलिनत्वम्। द्वितीया गुणाधानभ्रान्तिः, तत्र गुणाधानं द्विधं लौकिकं शास्त्रीयं चेति। समीचीन शब्दादिसम्पादनं लौकिकं, कोमलध्वनिना गातुम् अध्येतुं च तैलपान मरीचभक्षणादिना लोकाः प्रयतन्ते। मृदुस्पर्शाय लोकाः पुष्टिकरौ औषधाहारौ उपयुञ्जते। लावण्याय अभ्यङ्गोद्वर्तनदुकूललङ्कारान् उपसेवन्ते। सौगन्ध्याय स्रगालेपने धारयन्ति। गुणाधानं च देहे प्रायेण न पश्यामः। गायकाः अध्यापकाश्च प्रयतमानाः अपि बहवः ध्वनिसौष्ठवं न लभन्ते। बृहद्दर्वी अस्ति खलु, बृहद्दर्व्या प्रवेशनं क्रियते राज्यस्य। ध्वनिसौष्ठव भोजनकाले ध्वनिसौष्ठवं पुनश्च ध्वनिः उच्चध्वनिः आगच्छति। एवं काजु मृदु तथा तेषाम् उच्चारणं भवति। शृणोतु किल, मठे भवति नगरजयन्ती काले बहवः गणपाठिनः आयान्ति, तत्र वेदपाठं कुर्वन्ति, कथम् उच्चस्वरेण वेगेनापि कथयन्ति। एतस्य निन्दा क्रियते इति न, संसारे तु इदं सर्वम् आवश्यकं, मोक्षे तु इदं सर्वं प्रतिबन्धकम्। परन्तु संसारे अपि दुःखस्य हेतुः तु भवत्येव। एतत् सर्वं दुःखस्य हेतुः भवति। संसारे तु इदं इत्युक्ते एतत् सर्वम् इदानीं संसारेपि संसारे तु भोगः इष्यते खलु। अतः इदं सर्वं संसारेण कृते नास्ति, मुमुक्षूणां कृते इदं सर्वं। संसारिणः लोकवासनाम् इच्छन्ति, तत्तु सर्वं तेषाम् इष्टमेव। परन्तु दुःखस्य हेतुः तु तेषां कृते अपि अस्ति। दुःखहेतुः इति तदपि जानन्ति एव खलु, जानन्ति एव, जानन्तोपि न शक्नुवन्ति। मृदुस्पर्शोऽङ्गपुष्टिश्च न नियता। लावण्यसौगन्ध्ये अपि दुकूलस्रगादिनिष्ठे न तु देहनिष्ठे। शास्त्रीयं गुणम् आधातुं गङ्गास्नान शालग्रामतीर्थादिकं सम्पादयन्ति। शास्त्रीयं च गुणाधानं प्रबलेन शास्त्रान्तरेण अपोह्यते। यथा
न हिंस्यात् सर्वा भूतानि इत्यस्य अग्निशोमीयं पशुमालभेत इत्यनेन अपवादः तद्वत् प्रकृते प्रबलतरशास्त्रम् एतदन्यशास्त्रापेक्षया अत्यन्तमलिनो देहो देही चात्यन्तनिर्मलः उभयोरन्तरं ज्ञात्वा कस्य शौचं विधीयते इति। यद्यपि अनेन शास्त्रेण दोषापनयनं प्रतिषिध्यते न तु गुणाधानं, तथापि सतिविरोधिनि प्रबलदोषे गुणः आधातुम् अशक्यः इत्यर्थात् गुणाधानस्य प्रतिषेधः। अत्यन्तमालिन्यञ्च देहस्य विवेकचूडामणौ श्रूयते। त्वं मां सरुधिरस्नायु मेदो मज्जास्ति संकुलं पूर्णं मूत्रपुरीशाभ्यां स्थूलं निन्द्यम् इदं वपुः इति। तृतीया देहवासनासु तृतीया दोषापनयन भ्रान्तिः इति। दोषापनयनञ्च चिकित्सोक्तैः औषधैः मुखादि प्रक्षालनेन च लौकिकं शौचाचमनादिना वैदिकम् इत्युभयविधम्। चिकित्सया च रोगशान्तिः न नीयता, कदाचित् शान्तोऽपि रोगः पुनरुदेति। नवच्छिद्रैः निरन्तरं स्रवत्सु मलेषु रोमकूपैः असङ्ख्यातैः स्विन्ने गात्रे को नाम खेदेन प्रक्षालयितुं शक्नुयात्। अतः देहवासना मलिना। तदेतत् लोकशास्त्र देहवासनात्रयम् अविवेकिनाम् उपादेयत्वेन प्रतिभासमानमपि विविदिषोः वेदनोत्पत्ति विरोधित्वात् विदुषः ज्ञानप्रतिष्ठा विरोधित्वाच्च विवेकिभिः हेयम्। इदानीम् अत्र अस्याः प्रश्नस्य उत्तरं प्रायः अस्ति। इत्युक्ते सः विदुषः इदानीं कार्यकारणभावः इति इदानीं तत्त्वज्ञानं प्राप्तमस्ति, तथापि संस्कारमात्रम् अवशिष्टमस्ति। अतः ज्ञानप्रतिष्ठा न सम्भवति, ज्ञानम् उत्पन्नमपि तत्र प्रतिष्ठा न सम्भवति इति अतः कारणम्। इत्युक्ते आम्, तदपि अस्ति, तदपि एकः अंशः। रोगः मम देहे रोगः आगतः कथञ्चित् शमनीयः इत्यादिकं तत्र इत्युक्ते इदानीं तत्र योगिनः ये भवन्ति तेषां रोगः आगच्छति चेदपि तत्र ते तथा औषधसेवनं वा तथा किमपि न कुर्वन्ति। जानन्ति अनित्यं शरीरं नश्यति एव, अस्तु एषः रोगः आगतः चेत् अस्तु, परन्तु संसारिणां तु तथा नास्ति। मया धृतं यत् वस्त्रमस्ति तत्र मालिन्यम् आगतम् अथवा तत्र अग्निसम्पर्कः जातः, तावदापि भवत्याः किमपि न जातं, किं खलु? तथैव इदं शरीरं वस्त्रवत् ते चिन्तयन्ति, तथैव अनुभवन्ति। अतः रोगः जातः चेदपि कुत्र रोगः आगतः, यथा मम वस्त्रे तथैव शरीरे मम तु किमपि नास्ति। इदं सर्वं कदा सम्भवति? देहातिरिक्तः अहमस्मि इति यदि अनुभवः अस्ति, साक्षात्कारः, तेषां तथाविधसाक्षात्कारः अस्ति। पुनः अत्र प्रश्न एवम् अपि भवितुमर्हति, इदानीं देहे रोगः आगतः चेत् पीडा तु भवत्येव, न तेषां न भवति वा इति। तत्र एवं समाधानं वक्तुं शक्यते, यथा यदा ऑपरेशन् क्रियते तदानीम् एनेस्थीसिया इति स्थाप्यते, तदानीं तत्र किमपि कर्तनं क्रियते चेदपि अनुभवः न भवति। तद्वत् आत्मज्ञाने तावत् सामर्थ्यं स्यादेव, रोगः आगते चेदपि न अनुभूयते इति। तदेव साक्षात्कारः प्राप्तः। देहातिरिक्तस्य आत्मनः साक्षात्कारः अनन्तरं यदा मम अङ्गं न भवति इदं वस्त्रं, सत्यं वा? अतः वस्त्रं मलिनं चेत् अथवा वस्त्रे कदाचित् अग्निदाहो भवति चेदपि मम किमपि दुःखं न भवति, सत्यं वा? मम दाहो न भवति, अङ्गस्य वस्त्रस्य दाहे, तथैव तेषाम् अनुभवः।
तेषां तावत् सामर्थ्यमपि भवति स्वस्य रोगशमनं कर्तुमपि, तथापि ते न कुर्वन्ति। तथापि न कुर्वन्ति। तत्र एकं महत् सम्यक् उदाहरणमस्ति। वृन्दावने गोवर्धनपर्वतस्य समीपे एके प्रसिद्धाः महान्तः आसन्। ते प्रतिदिनं 100 गोपालसहस्रनाम्नः पारायणं कुर्वन्ति स्म, अनन्तरं गोवर्धनपरिक्रमां कुर्वन्ति स्म। तेषां कदाचित् पेरालिसिस् इति रोगः आगतः। तदानीं अन्ये महात्मानः आसन्, ते जानन्ति स्म तेषां तावत् सामर्थ्यम् अस्ति, किं भवन्तः स्वकीयं किं सम्पूर्णस्य भारतस्य पेरालिसिस् सम्यक् कर्तुं शक्नुवन्ति इति, तावत् नामबलम् अस्ति इति। तैरुक्तं मशकस्य नाशार्थं ब्रह्मास्त्रप्रयोगः कुतः कर्तव्यः इति। अतः तेषां तादृशी बुद्धिः भवति, देहेषु यः रोगः भवति। यथा योगिनां विषये किमस्ति, शरीरे कः रोगः आगच्छति ते किमपि औषधीयकार्यं न स्वीकुर्वन्ति। तर्हि शरीरेण साकं ते अस्माकं शरीरमस्ति। एवम् उच्यते कि मानव जन्म यदस्ति तत् बहु कष्टेन लभ्यते। तर्हि एतावत् कष्टेन वयं मनुष्ययोन्याम् आगतः, तथापि यदि योग्यवस्थायां गच्छामः चेत् तत् शरीरस्य तेन प्राप्तं खलु फलं मनुष्यजन्मनः। मनुष्यशरीरप्राप्तेः लक्ष्यं किं? तत् लक्ष्यं प्राप्यते। अतः ततः परं प्राप्तस्य लक्ष्यमपि मोक्षः एव। तदेव आत्मसाक्षात्कारः प्राप्तः खलु। मुक्तेः अनन्तरं पुनः शरीररूपं नास्ति। लक्ष्यप्राप्तिपर्यन्तम् इदं शरीरं संरक्षति। यदा वयं विदेहमुक्तिः भवति, केवलं वयं जीवन्मुक्तः। जीवनमुक्तिः भवति, तदा वयं सर्वं कार्यं कुर्मः, किन्तु तस्मिन् विरक्तिः न भवति, आसक्तिः न भवति। तर्हि यदि तदवस्थायां यदि शरीरे किमपि क्लेशः जायते तर्हि तदा औषधीकार्यं तदानीम् औषधम् आवश्यकं भवति, तस्य न आवश्यकं। भक्तः यच्छति। भक्तः यच्छति, परन्तु तस्य न आवश्यकम्। अतः देहवासना मलिना इति। एतत् त्रिविधवासनाक्षयानन्तरं चित्तविश्रान्तौ सत्यां तत्त्वज्ञानेन मोक्षरूपफलं सिद्ध्यति। चित्तविश्रान्तेः अभावे तु संशयविपर्ययौ प्रसज्येयाताम्, तौ च अज्ञानमिव मोक्षप्रतिबन्धकौ। अतएव भगवतोक्तम् अज्ञश्च श्रद्धधानश्च संशयात्मा विनश्यति, नायं लोकोऽस्ति न परो न सुखं संशयात्मनः इति। विपर्ययो नाम अज्ञानम्, अश्रद्धा। विपर्ययो नाम अश्रद्धा। अज्ञानविपर्ययौ केवलं मोक्षमात्रविरोधिनौ, संशयस्तु भोगमोक्षयोः उभयोरपि विरोधी। एवम् अज्ञानम् इत्युक्ते न जानाति, विपर्ययः नाम ज्ञात्वापि तत्त्वं ज्ञात्वापि तत्र श्रद्धा न भवति तस्य। अत्र तथा ग्रन्थे विपर्ययो नाम अश्रद्धा इति प्रतिपादितम्। हाँ, पुनः पार्थक्येन स्वीकरणम् अपि अस्ति। अज्ञानविपर्ययौ मोक्षमात्रविरोधिनौ एव। आगच्छ, इदानीं वदामि। अश्रद्धा इति उक्तं। ज्ञानविपर्ययो इत्यत्र विपर्ययशब्दस्य अश्रद्धा इति व्याख्यानं तत्र स्वीकृतम्। गुरुवाक्येषु शास्त्रवाक्येषु च। अज्ञानमिति अत्यन्तं व्यापकम् अर्थं कथयति वेदान्तदृष्ट्या। अज्ञानस्य कार्यं करो अज्ञानमेव। अतः इदानीम् अर्थसङ्कोचनं करोति। तस्मात्
अज्ञानविपर्ययो मोक्षमात्रविरोधिनौ संशयस्तु भोगमोक्षयोः उभयोरपि विरोधी तस्य पर इदानीं तर्हि तत्त्वं न जानाति इत्यतः अज्ञानमस्ति, तत्त्वं विपरीततया गृहीतवान् इत्यतः विपर्ययः। एवम् एवं तर्हि तत्तु मिथ्याज्ञानं इदानीं विपर्ययो नाम श्रद्धा इति। तर्हि तत्त्वं विपरीतरूपेण गृहीतम् इत्युक्ते मिथ्याज्ञानरूपेण। विद्यमानम् एतत् तत्र विपर्यये श्रद्धा प्रसिद्धा अस्ति। संशयस्य श्रद्धा इति व्याख्यानं अतः मिथ्याज्ञानं प्रकारान्तरेण ज्ञातश्च विपर्ययः विपर्ययो नाम मिथ्या मिथ्याज्ञानम् एवं तत् प्रसिद्धमस्ति, तत्तद् स्वीकर्तुं शक्यते। इदानीं प्रतिबन्धकौ कस्य प्रतिबन्धकौ मोक्ष न मोक्षस्य। मोक्षप्रतिबन्धकत्वमस्ति खलु विपरीतज्ञानस्य मोक्षप्रतिबन्धकत्वमस्ति, अज्ञानस्य अपि अस्ति प्रतिबन्धकत्वम्। संशयस्तु भोगमोक्षयोः उभयोरपि विरोधी तस्य परस्परविरुद्धकोटिद्वय अवलम्बितत्वात् यदा संसारसुखाय प्रवृत्तिः तदा मोक्षमार्गे बुद्धिः तां निरुणद्धि यदा च मोक्षमार्गे प्रवृत्तिः तदा संसारबुद्धिः तां प्रतिबध्नाति तस्मात् संशयात्मनः न किञ्चित् सुखमस्ति इति मुमुक्षुणा सर्वथा संशयश्छेतव्यः अतएव श्रूयते संसारेण संसारिणा हाँ एवं सत्यं संसारिणा अतएव श्रूयते छिद्यन्ते सर्वसंशयाः इत्यादि विपर्ययस्यापि निदागः उदाहरणं ऋभुः परमकरुणया निदागस्य गृहम् एत्य बहुधा तं बोधयित्वा निर्जगाम बुद्धेऽपि तद् उपदिष्टे तत्त्वे अश्रद्धधानः निदागः कर्माण्येव परमपुरुषार्थः हेतुः इति विपर्ययं स्वीकृत्य कर्मानुष्ठाने यथापूर्वं प्रवृत्तः सोऽपि शिष्यस्य परमपुरुषार्थभ्रंशो मा भूत् इति कृपया गुरुः पुनरागत्य तं बोधयामास तदपि विपर्ययं न जहौ तृतीयेन तु बोधेन विपर्ययं परित्यज्य विश्रान्तिम् अलभत एवं तस्य कर्मानुष्ठाने अनुष्ठान व्यसनं निदागस्य पुनः एवं रूपेण अश्रद्धापि गुरुना उपदिष्टं चेदपि वारं वारम् उपदिष्टं चेदपि न स्वीकृतं अतः अश्रद्धा इति। न परन्तु अस्य तथा एतादृशं न जातं खलु अन्यः किमपि अन्यद् उक्तवान् परन्तु सर्वदा श्रद्धा संशयमूलिका भवति इत्यपि मूला भवति इत्यपि वक्तुं शक्यते वा क्वचित् विषयः चेतव्यः इत्युक्ते यथार्थनिश्चयः सम्पादनीयः। विश्रान्तचित् इदानीं निदागः चित्तविश्रान्तिम् अलभत विश्रान्तचित्तस्य तु मनोनाशेन जगदेव प्रलीयते जगत्प्रतिभासरहितस्य ब्रह्मविदः देहव्यवहारोऽपि विनैव स्वप्रयत्नं परमेश्वरप्रेरितेन प्राणवायुना निष्पाद्यते अतएव छन्दोगा आमनन्ति नोपजनं स्मरनिदं शरीरं स यथा प्रयोग्य आचरणे युक्तः एवमेवायमस्मिन् शरीरे प्राणो युक्तः इति नोपजनं नाम जनानां समीपे वर्तमानमिदं शरीरं न स्मरन् ब्रह्मविद् वर्तते पार्श्वस्थाः जनाः एव तत्त्वविदः शरीरं पश्यन्ति
स्वयं तु निर्मनस्कत्वात् मदीयमिदं शरीरम् इति न स्मरति। रथशकटादि वहने प्रयोक्तुम् अर्हः अश्वबलिवर्दादिः शिक्षितः अश्वबलिवर्दादिः स यथा सारथिना मार्गस्याचरणे प्रेरितः पुनः पुनः सारथि प्रयत्नम् अनपेक्ष्य स्वयमेव रथशकटादिकं पुरोवर्ती ग्रामे नयति, एवमेवायं प्राणवायुः परमेश्वरेण अस्मिन् शरीरे नियुक्तः सत्यसति वा जीवप्रयत्ने व्यवहारं निर्वाहयति। भागवतेऽपि स्मर्यते, देहं विनश्वरमवस्थितमुत्थितं वा सिद्धो न पश्यति यतोऽध्यगमत्स्वरूपं दैवादुपेतमथ दैववशादपेतं वासो यथा परिकृतं मदिरामदान्धः इति। तत्त्वज्ञानानन्तरमपि ब्रह्मवित्सु वर्तते वैलक्षण्यं विश्रान्ति तारतम्यात्। तदेव तारतम्यम् अभिप्रेत्य श्रूयते आत्मक्रीडा आत्मरतिः क्रियावानेश ब्रह्मविदां वरिष्ठः इति। अत्र चत्वारः प्रतीयन्ते। ब्रह्मवित् प्रथमः, ब्रह्मविद्वरः द्वितीयः, ब्रह्मविद्वरीयान् तृतीयः, ब्रह्मविद्वरिष्ठः चतुर्थः। त एते सप्तसु योगभूमिषु चतुर्थीं योगभूमिम् आरभ्य क्रमेण भूमिका चतुष्टयं प्राप्ताः इत्यवगन्तव्यम्। भूमयश्च महर्षिणा वसिष्ठेन दर्शिताः। ज्ञानभूमिः शुभेच्छाख्या प्रथमा समुदाहृता, विचारणा द्वितीया तु तृतीया तनुमानसा, सत्त्वापत्तिश्चतुर्थी स्यात् ततो संसक्तिनामिका, पदार्थाभाविनी षष्ठी सप्तमी तुर्यगा स्मृता इति। बहुजन्मानि भ्रमन् कदाचित् मानवतां प्राप्तः जीवः दुस्तरात् संसारात् मुक्त्यर्थं दीर्घां यात्रां करोति। तस्यां यात्रायां भवन्ति सप्तसोपानानि। शुभेच्छा, विचारणा, तनुमानसा, सत्त्वापत्तिः, असंसक्तिः, पदार्थाभावना, तुर्यगा इति। तत्रादौ शुभेच्छा। स्थितः किं मूढ एवास्मि प्रेक्षेऽहं शास्त्रसज्जनैः, वैराग्यपूर्वमिच्छेति शुभेच्छेत्युच्यते बुधैः। धिक् माम्, अहं किमर्थमेतादृशः मूढोऽस्मि, अविवेक्यस्मि, मया एतावता केवलं महद्दुःखमेवानुभूतम्। इदानीं वा शास्त्रार्थविचारेण गुरूपदेशेन च ज्ञानम् अवाप्य कथञ्चिदपि आत्मसाक्षात्कारः प्राप्तव्यः। एतादृशेन दृढविश्वासेन उत्कटवैराग्येण च युक्ता इच्छा शुभेच्छा। अन्येषां धर्मार्थकामरूप पुरुषार्थाणाम् अस्पृष्टत्वात् एषा इच्छा शुभेच्छा। इदमेव ज्ञानभूमिकायाः प्रथमं सोपानम्। द्वितीया विचारणा। शास्त्रसज्जनसम्पर्कवैराग्याभ्यासपूर्वकं सद्विचारप्रवृत्तिर्या रोचते सा विचारणा। वेदवेदान्तादीनाम् अध्ययनं, सत्पुरुषैः ज्ञानिभिः सह सहवासः, प्रापञ्चिकविषयेभ्यः दृढवैराग्यं, गुरुशुश्रूषा, सदाचारः, ध्यानादिना च प्रवर्तमाना एषा सद्विचारप्रवृत्तिः विचारणा इत्यभिधीयते। प्रवृत्तिश्च अत्र गुरुवाक्यस्य श्रवणमननरूपा। इदं च ज्ञानभूमिकायाः द्वितीयं सोपानम्। तृतीया तनुमानसा। विचारणा शुभेच्छाभ्याम् इन्द्रियार्थेष्वसक्तता, यत्र सा तनुतामेति प्रोच्यते तनुमानसा। मनसः रूपरसादि प्रापंचिक विषयेषु अनासक्तिः निवृत्तिश्च विचारणा शुभेच्छयोः फलम्। अस्यां भूमौ मनसः चापल्यं क्षीणतां याति। तनुमानसा च साधनचतुष्टय संपत्त्यादि पूर्वक श्रवणमननाभ्यां सहिता
निदिध्यासनाय मनसः इन्द्रियार्थेषु शब्दादि विषयेषु अग्रहणपर्यन्ता असक्तता तदुत सविकल्प समाधिरूपा सूक्ष्मता तथा च तनुमानसा सविकल्प समाधिरेव। इदं ज्ञानभूमिकायाः तृतीयं सोपानम्। चतुर्थं सत्त्वापत्तिः। भूमिका त्रितयाभ्यासात् चित्तेऽर्थविरतेर्वशात् सत्यात्मनि स्थितिशुद्धे सत्त्वापत्तिरुदाहृता। सत्त्वं नाम आत्मा, तस्य आपत्तिः प्राप्तिः सत्त्वापत्तिः। शुभेच्छा विचारणा तनुमानसानां तिसॄणां ज्ञानभूमिकानां निरन्तराभ्यासेन मनः बाह्यप्रापञ्चिकविषयसंस्कारान् अशेषेण जहाति। तदा मनः मायया मायामलेन च विमुक्तं भवति। तदानीमेव सत्यज्ञानानन्दस्वरूपपरिशुद्धात्मनः प्रकाशो जायते। एषा स्थितिः निर्विकल्पसमाधिः। इदं च ज्ञानभूमिकायाः चतुर्थं सोपानं भवति। एवं सत्त्वापन्नः ब्रह्मविद् इत्युच्यते। पंचमम् असंसक्तिः। दशाचतुष्टयाभ्यासात् असंसर्गफलाचया रूढसत्त्वचमत्कारा प्रोक्ता संसक्तिनामिका। न विद्यते अज्ञानं तत्कार्ये संसक्तिः यत्र सा असंसक्तिः। शुभेच्छा विचारणा तनुमानसा सत्त्वापत्तिः इति चतुसॄणां भूमिकानाम् अभ्यासेन मनः बाह्येषु तथा आभ्यन्तरविषयेषु आसक्तिं जहाति। प्राप्तः आत्मसाक्षात्कारः अनेन परिपक्वतां लभते। रूढः नाम उपचितः सत्त्वस्य सर्वाधिष्ठानात्मनः चमत्कारः नाम साक्षात्कारः। एषा स्थितिः पदार्थाभावना षष्ठी ज्ञानभूमिका। एतत् सोपानारूढः ब्रह्मविद्वरः इत्युच्यते। भूमिका पंचकाभ्यासात् स्वात्मारामतया भृशम् आभ्यन्तराणां बाह्यानां पदार्थानाम् अभासनात् परप्रयुक्तेन चिरं प्रयत्नेनावबोधनं पदार्थाभाविनी नाम षष्ठी भवति भूमिका। शुभेच्छा विचारणादिषु पंचभूमिकासु यः साधकः साफल्यम् अनुभवति स एव अन्तिमज्ञानभूमिकायां प्रवेष्टुं योग्यः। तदा सः साधकः स्वात्मारामो भवति, नाम स्वात्मनि एव रमणं करोति, सर्वत्र परिशुद्धम् आत्मवस्तु पश्यति। सः अन्यैः प्रेरितः एव व्यवहारं बालकवत् उन्मत्तवत् करोति। एषः ब्रह्मविद् वरीयान्। सप्तमं तुर्यगा इति। भूमिषट्कच्चिराभ्यासात् द्वैतस्यानुपलम्भनात् यत्स्वभावैकनिष्ठत्वं सा ज्ञेया तुर्यगा स्थितिः। हाँ उच्यते। सप्तमी ज्ञानभूमिका तुर्यगा। अत्र योगी अस्यां भूमिकायां योगी द्वैतबुद्धिं सर्वथा जहाति। सः संपूर्णरूपेण आत्मभावे स्थितः अद्वितीयः परमशान्तो भवति। जाग्रत् स्वप्न सुषुप्ति इति अवस्थात्रयम् अतिक्रम्य या स्थितिः लभ्यते सा तुर्यगा इत्युच्यते। एतत् उक्त भूमिका त्रितयम् आदौ उक्त भूमिका त्रितयं ब्रह्मविद्यायाः साधनान्येव
न तु विद्याकोटौ अन्तर्भवन्ति। तासु भूमिकासु भेदसत्यत्वबुद्धेः अनिवर्तितत्वात् अत एव एतत् जागरणम् इति व्यपदिश्यते। ततः वेदवाक्यान् निर्विकल्पकः ब्रह्मात्मैक्य साक्षात्कारः चतुर्थी भूमिका फलरूपा सत्त्वापत्तिः। चतुर्थभूमौ सर्वजगत् उपादानस्य ब्रह्मणः वास्तवम् अद्वितीय सत्ता स्वभावं निश्चित्य तस्मिन् ब्रह्मणि आरोपित जगच्छब्द नामाभिधेययोः नामरूपयोः मिथ्यात्वम् अवगच्छति। तदेतद् भूमिकाद्वयं पूर्वोक्त अस्यां चतुर्थभूमौ प्राप्ता या सत्त्वापत्तिः सः योगी ब्रह्मविद् इत्युच्यते। सेयं भूमि पूर्वोक्त जागरणापेक्षया स्वप्नः। तत्र चोच्यते अद्वैते स्थैर्यमायाते द्वैते च प्रशमङ्गते पश्यन्ति स्वप्नवल्लोकं चतुर्थीं भूमिकामिताः इति। पंचम्यादयस्तिस्रः भूमयः जीवन्मुक्तेः अवान्तरभेदाः एव। ते च निर्विकल्पसमाध्यभ्यासकृतेन विश्रान्ति तारतम्येन सम्पाद्यन्ते। पंचम भूमिकायां योगी निर्विकल्पकात् स्वयमेव व्युत्तिष्ठते। सोऽयं योगी ब्रह्मविद् वरः। षष्ठभूमौ निर्विकल्पकात् अन्यैः बोधितः अन्यैः प्रेरितः व्युत्तिष्ठते। सोऽयं ब्रह्मविद् वरीयान्। तदेतद् भूमिकाद्वयं सुषुप्तिः गाढसुषुप्तिः इति च अभिधीयते। अत्र स्मर्यते अन्तःशून्यो बहिःशून्यः शून्यकुम्भ इवाम्बरे अन्तःपूर्णो बहिःपूर्णः पूर्णकुम्भ इवार्णवे। गाढं निर्विकल्पसमाधिं प्राप्तस्य संस्कारमात्रशेषस्य चित्तस्य मनोराज्यं कर्तुं बाह्यपदार्थान् ग्रहीतुं वा सामर्थ्याभावात् आकाशावस्थितकुम्भवत् अन्तर्बहिः शून्यत्वम्। स्वयं प्रकाश सच्चिदानन्दैकरसे ब्रह्मणि निमग्नत्वेन बहिश्च सर्वत्र ब्रह्मदृष्ट्या समुद्रमध्ये स्थापित जलपूर्णकुम्भवत् अन्तर्बहिः पूर्णत्वम् इति। तुरीयाभिधां सप्तमभूमिं प्राप्तस्य योगिनस्तु स्वतः परतो वा व्युत्थानमेव नास्ति। एतदेव आश्रित्य उक्तं देहं विनश्वरम् अवस्थितम् उत्थितं वा इत्यादि भागवते। अस्य लौकिकदृष्टान्तः कः इत्युक्ते यथा मदिरामदान्तः मदिरां पीत्वा सः सम्यक् मार्गे पतितः सः न जानाति मम उपरि वासः अस्ति वा नास्ति वा, अहं कुत्र गच्छन् अस्मि, किं कुर्वन् अस्मि, किं कथयन् अस्मि इत्यादि। तद्वदेव स्थितिः भवति एतेषां ब्रह्मविद् इत्यादीनां। वरिष्ठः न, सः तु गतः इत्युक्ते तस्य व्युत्थानं नास्ति, सः निर्विकल्पसमाधौ एव भवति। वरिष्ठः न, ब्रह्मविद्वरः ब्रह्मविद्वरीयः नास्ति, जीवन्मुक्तः एव। इति एवं सत्यं तथैव वक्तव्यम्। एतदनुसारं व्युत्थानमेव नास्ति, निर्विकल्पसमाधौ एव अस्ति, तथैव वक्तव्यं। ब्रह्मविद्वरिष्ठः तुर्यगां स्थितिं प्राप्तः इति।
यतोहि भेदः तथैव तत्र प्रदर्शितः। भवत्या इदानीं यत् उदाहरणं दर्शितं हा तत्र उदाहरणे हा सः किं प्रज्ञाशून्यस्थितौ अस्ति इति खलु उक्तं। हा एषः ब्रह्मविद् परैः उत्थाप्यते सः निर्विकल्पकात् स्वयं तु न उत्तिष्ठति। अनन्तरं तस्य यः व्यवहारः अस्ति सः एतादृशः मदिरमदान्धस्य यथा उत्थितस्य ब्रह्मविद् यः तस्य वरिष्ठस्य तु उत्थितिरेव नास्ति। इत्थं सप्तज्ञानभूमिकाः निरूपिताः। एवं प्रकारेण ग्रन्थम् आधारीकृत्य वासनात्रैविध्यम् आध्यात्मिक्यः सप्तभूमिकाः निरूपिताः। वसिष्ठः अस्ति वा? साधारणलोकानां द्विधा वासना ज्ञानप्राप्तौ भवति। लोकवासना देहवासना। ये शास्त्रं पठन्ति शास्त्रपण्डिताः भवन्ति तेषां तृतीयवासना अस्ति शास्त्रं। शास्त्रे वासना दोषः सम्पूर्णं रामायणं पूर्णरामायणकथां कृत्वा रामसीतयोः सत्सम्बन्धः। मम अभिप्रायः एवमस्ति शास्त्रवासना यदि दोषः एव कुर्वन्ति शास्त्रमध्येतव्यं वासना न भवेत् एतादृशी यथा उक्ता। इत्युक्ते तत्र कथम् उक्तमासीत् पाठव्यसनमिति। सः आयुषत्रयं शास्त्रम् अधीतवान्, चतुर्थायुषे अपि सः इतोपि शास्त्रम् अध्येतुम् इच्छति। सा वासना प्रतिषिध्यते। यदा तु कालः अस्ति शास्त्राध्ययनस्य तावत्पर्यन्तम् अध्येतव्यम् आजीवनं सः अध्ययनमेव कृतवान् इति। अतं ज्ञानं क्रियाशून्यं निष्क्रियः न भवेत्। जानाति इच्छति यतते इति खलु क्रमः। अध्येतव्यं ज्ञानं सम्पादनीयं ततः परम् आचरणे आचरणं। प्रथम स्टेप् मध्ये एव वासना न भवेत्। वासना कदा उच्यते? यदा आजीवनं केवलं शास्त्रमेव अध्येतव्यम्। अद्य एतत् शास्त्रं नास्ति रुचिः इति न। रुचिः भवेत् आदौ, अन्यथा अध्ययनेन प्रवृत्तिः न भवति। अध्ययनं तु कर्तव्यम्। अध्ययनं कृत्वा अधीत्य विषयस्य अर्थस्य अनुष्ठानं कर्तव्यम्। शास्त्राध्ययनं नास्ति चेत् ज्ञानमपि न लभ्यते खलु। तद् वक्तव्यं। सम्पूर्णं श्लोकं वदतु। ग्रन्थमभ्यस्य मेधावी ज्ञानविज्ञानतत्परः न तु शास्त्रतत्परः। शास्त्रे आसक्ति न, शास्त्रस्य ज्ञाने आसक्ति। शास्त्रोपदिष्टार्थे तस्य रुचिः भवेत्। शास्त्रोपदिष्टा फलप्राप्तौ तस्य रुचिः भवेत्। अनन्तरं तत्र स्वयं उक्तं खलु फलालमिव धान्यार्थे त्यजेत् ग्रन्थमशेषः। ग्रन्थः त्यक्तव्यः इत्युक्तं शास्त्रं त्यक्तव्यम् इत्युक्तं, न तु शास्त्रार्थः त्यक्तव्यः। शास्त्रार्थः इत्युक्ते केशः शास्त्रार्थः न, शास्त्रेण उपदिष्टः यः अर्थः। शास्त्रस्य हेतु अर्थोऽभिधेयः प्रयोजनं। शास्त्रस्य हेतु प्रयोजनं परमं फलं। तदभिमुखतया उद्यमः करणीयः।